मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। एतद्विषये वयम् इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अधः रमेशराधयोः अद्यतनकार्याणां पट्टिका अस्ति। सावधानेन पठन्तु। रमेशः अद्य एतानि कार्याणि कृतवान्। अद्य अहं 6 वादने उत्थितवान्। अहं 6 वादने स्नानं कृतवान्। उपाहारानन्तरं विद्यालयं गतवान्। पाठं पठितवान्। सायङ्काले मित्रेण सह क्रीडितवान्। राधायाः कार्याणि एवं सन्ति। अद्य अहं 6 वादने उत्थितवती। अहं 6 वादने स्नानं कृतवती। उपाहारानन्तरं ग्रन्थालयं गतवती। ततः पुस्तकानि आनीतवती। सायङ्काले सख्या मिलितवती। रमेशस्य राधायाः च अद्यतनकार्याणां पट्टिका अत्र अस्ति। अद्य भवान् यानि यानि कार्याणि कृतवान् तानि एतेन क्रमेण वदतु। यथा अद्य अहं 7 वादने उत्थितवान्। अद्य अहं 6:30 वादने उत्थितवान्। 7 वादने स्नातवान्। 8 वादने ध्यानं कृतवान्। 9:30 वादने महाविद्यालयं गतवान्। 5 वादने क्रीडितवान्। अद्य भवती यानि यानि कार्याणि कृतवती तानि एतेन क्रमेण वदतु। अद्य अहं 8 वादने उत्थितवती। 9 वादने चायं पीतवती। 10 वादने वित्तकोशं गतवती। 11:30 वादने नृत्याभ्यासं कृतवती। 1 वादने आहारं सेवितवती। अद्य भवतः पिता भ्राता वा यानि यानि कार्याणि कृतवान् तानि एतेन क्रमेण वदतु। यथा अद्य मम पिता 6 वादने उत्थितवान्। अद्य मम पिता 5 वादने उत्थितवान्। सः 6 वादने स्नानं कृतवान्। 6:30 वादने देवं पूजितवान्। 7 वादने अल्पाहारं सेवितवान्। 10 वादने चिकित्सालयं गतवान्। भ्राता किं किं कृतवान् इति वदतु। अद्य मम भ्राता 6 वादने उत्थितवान्। सः 7 वादने योगासनं कृतवान्। सः 9:30 वादने विद्यालयं गतवान्। 12 वादने ततः प्रत्यागतवान्। 4 वादने मित्रेण मिलितवान्। भूतकृदन्तानां लङ्लकारस्य रूपाणां च अर्थे यद्यपि शास्त्रीयः भेदः अस्ति तथापि व्यावहारिकप्रयोगे तयोः अविशेषेण नाम समानार्थकतया प्रयोगः क्रियते। इदानीं तद्विषये एकः अभ्यासः अस्ति। भूतकृदन्तानां स्थाने
लङ्लकाररूपाणां प्रयोगं कुर्वन्तु। यथा बालकः कन्दुकेन क्रीडितवान्, अत्र भूतकृदन्तस्य प्रयोगः अस्ति। बालकः कन्दुकेन अक्रीडत्, अत्र लङ्लकारस्य प्रयोगः अस्ति। अग्रे अहं चायं पीतवान्। अहं चायम् अपिबम्। सुषमा नृत्याभ्यासं कृतवती। सुषमा नृत्याभ्यासम् अकरोत्। मुकुन्दराजः ग्रन्थं रचितवान्। मुकुन्दराजः ग्रन्थम् अरचयत्। एते शिलाखण्डान् क्षिप्तवन्तः। एते शिलाखण्डान् अक्षिपन्। ते युतकं धृतवन्तः। ते युतकम् अधरन्। अहं दूरदर्शने चलनचित्रं दृष्टवान्। अहं दूरदर्शने चलनचित्रम् अपश्यम्। सः मातुलाय पत्रं लिखितवान्। सः मातुलाय पत्रम् अलिखत्। राजीवः सङ्गीतं श्रुतवान्। राजीवः सङ्गीतम् अशृणोत्। एते विदूषकं दृष्ट्वा हसितवन्तः। एते विदूषकं दृष्ट्वा अहसन्। वयं विपणिं गतवन्तः। वयं विपणिम् अगच्छाम। अग्रिमः अभ्यासः अस्ति लङ्लकारान्तरूपाणां स्थाने भूतकृदन्तानां प्रयोगं कुर्वन्तु। यथा प्रकाशः कार्यालयम् अगच्छत्, प्रकाशः कार्यालयं गतवान्। सन्ध्या कन्याकुमारीम् अगच्छत्। सन्ध्या कन्याकुमारीं गतवती। सभायां स्थिताः सभ्याः करताडनम् अकुर्वन्। सभायां स्थिताः सभ्याः करताडनं कृतवन्तः। महिलाः गीतानि अलिखन्। महिलाः गीतानि लिखितवत्यः। एते गीतगोविन्दकाव्यम् अपठन्। एते गीतगोविन्दकाव्यं पठितवन्तः। अहम् अद्य गृहे एव अतिष्ठम्। अहम् अद्य गृहे एव स्थितवान्। भवन्तः स्तोत्रम् उच्चैः अगायन्। भवन्तः स्तोत्रम् उच्चैः गीतवन्तः। अरविन्दः कन्दुकम् अगृह्णात्। अरविन्दः कन्दुकं गृहीतवान्। एताः उत्तमानि वाक्यानि अवदन्। एताः उत्तमानि वाक्यानि उक्तवत्यः। वयम् आचार्यस्य हितवचनम् अस्मराम। वयम् आचार्यस्य हितवचनं स्मृतवन्तः। सैनिकाः देशम् अरक्षन्। सैनिकाः देशं रक्षितवन्तः। दिवाकरस्य अद्यतनदिनचर्या अत्र लिखिता अस्ति। दिवाकरः अद्य प्रातः 7 वादने उत्थितवान्। 8 वादने सः स्नानं कृतवान्। अनन्तरम् उपाहारं स्वीकृतवान्। 10 वादने सः कार्यालयं गतवान्। तत्र कार्यं कृतवान्। व्यवहारसम्बन्धीनि पत्राणि लिखितवान्। अनन्तरं तानि पत्राणि प्रेषितवान्। तदा
पत्रवितारकः आगत्य पत्राणि दत्तवान्। दिवाकरः तानि पत्राणि पठितवान्। किम् उत्तरं लिखामि इति चिन्तितवान्। उत्तरं श्वः लेखिष्यामि इति सः निर्णीतवान्। सायङ्काले गृहम् आगतवान्। विपणिं गत्वा वस्तूनि क्रीतवान्। रात्रौ आकाशवाणीवार्तां श्रुतवान्, किन्तु दूरदर्शनं न दृष्टवान्। 10 वादने निद्रां कृतवान्। अत्र कानिचन वाक्यानि लिखितानि सन्ति। तेषु एकैकं वाक्यं पठित्वा प्रतिवाक्यं नूतनं वाक्यद्वयं वदन्तु। यथा दिवाकरः प्रतिदिनं 6 वादने उत्तिष्ठति। दिवाकरः अद्य 6 वादने उत्थितवान् वा? न, दिवाकरः अद्य 7 वादने उत्थितवान्। दिवाकरः प्रतिदिनं 8 वादने स्नानं करोति। दिवाकरः अद्य 8 वादने स्नानं कृतवान् वा? आम्, दिवाकरः अद्य 8 वादने स्नानं कृतवान्। दिवाकरः प्रतिदिनं स्नानानन्तरम् उपाहारं स्वीकरोति। दिवाकरः अद्य स्नानानन्तरम् उपाहारं स्वीकृतवान् वा? आम्, स्नानानन्तरम् उपाहारं स्वीकृतवान्। सः प्रतिदिनं कार्यालयकार्यं करोति। सः अद्य कार्यालयकार्यं कृतवान् वा? आम्, सः अद्य कार्यालयकार्यं कृतवान्। सः प्रतिदिनं व्यवहारसम्बन्धीनि पत्राणि लिखति। सः अद्य व्यवहारसम्बन्धीनि पत्राणि लिखितवान् वा? आम्, सः अद्य व्यवहारसम्बन्धीनि पत्राणि लिखितवान्। पत्रवितारकः प्रतिदिनं पत्राणि ददाति। पत्रवितारकः अद्य पत्राणि दत्तवान् वा? आम्, पत्रवितारकः अद्य पत्राणि दत्तवान्। दिवाकरः प्रतिदिनं विपणिं गच्छति। दिवाकरः अद्य विपणिं गतवान् वा? आम्, दिवाकरः अद्य विपणिं गतवान्। प्रतिदिनं मित्रैः मिलति। सः अद्य मित्रैः मिलितवान् वा? न, मित्रैः न मिलितवान्। सः प्रतिदिनं ध्यानं करोति। सः अद्य ध्यानं कृतवान् वा? न, अद्य ध्यानं न कृतवान्। दिवाकरः प्रतिदिनं क्रीडति। दिवाकरः अद्य क्रीडितवान् वा? न, अद्य न क्रीडितवान्। सः प्रतिदिनं दूरदर्शनं पश्यति। सः अद्य दूरदर्शनं दृष्टवान् वा? न, अद्य दूरदर्शनं न दृष्टवान्। इदानीम् अग्रिमः अभ्यासः। आवरणे विद्यमानेषु शब्देषु उचितं शब्दं रिक्तस्थाने लिखन्तु। यथा बालिकाः विद्यालयं गतवन्तः, गतवत्यः, गतवती। बालिकाः विद्यालयं गतवत्यः। कर्मकराः कार्याणि कृतवत्यः, कृतवन्तः, कृतवान्। कर्मकराः कार्याणि कृतवन्तः। भगिन्यः पत्राणि लिखितवती,
लिखितवत्यः लिखितवन्तः भगिन्यः पत्राणि लिखितवत्यः गुरुः प्रश्नं पृष्टवान् पृष्टवन्तः पृष्टवत्यः गुरुः प्रश्नं पृष्टवान् अहं वित्तकोशतः धनम् आनीतवन्तः आनीतवत्यः आनीतवान् अहं वित्तकोशतः धनम् आनीतवान् महिलाः मालाः रचितवन्तः रचितवत्यः रचितवती महिलाः मालाः रचितवत्यः राष्ट्राध्यक्षः आज्ञां प्रेषितवन्तः प्रेषितवान् प्रेषितवत्यः राष्ट्राध्यक्षः आज्ञां प्रेषितवान् कः अपि विषयं न ज्ञातवान् ज्ञातवन्तः ज्ञातवत्यः कः अपि विषयं न ज्ञातवान् सर्वे जनाः फलानि खादितवत्यः खादितवन्तः खादितवान् सर्वे जनाः फलानि खादितवन्तः निर्देशकः सर्वान् सूचितवन्तः सूचितवान् सूचितवत्यः निर्देशकः सर्वान् सूचितवान् बालिकाः पुस्तकानि गृहीतवत्यः गृहीतवती गृहीतवन्तः बालिकाः पुस्तकानि गृहीतवत्यः अग्रिमः अभ्यासः आवरणे विद्यमानेषु त्रिषु रूपेषु शुद्धरूपं रिक्ते स्थाने लिखन्तु यथा छात्रः प्रश्नं पृच्छितवान् पृष्टवान् प्रष्टवान् छात्रः प्रश्नं पृष्टवान् निर्मला गीतं श्रुतवती शृणुतवती श्रुतवती निर्मला गीतं श्रुतवती प्रधानमन्त्री विदेशं गच्छितवान् गतवान् गच्छवान् प्रधानमन्त्री विदेशं गतवान् यमुना मातामहस्य गृहे स्थितवती तिष्ठितवती तिष्ठवती यमुना मातामहस्य गृहे स्थितवती बालकः कन्दुकं गृह्णीतवान् गृहीतवान् ग्रहीतवान् बालकः कन्दुकं गृहीतवान् अग्रजः शाकानि क्रीतवान् क्रीणितवान् क्रीणीतवान् अग्रजः शाकानि क्रीतवान् शिशुः उच्चैः रोदितवान् रुदितवान् रोदयितवान् शिशुः उच्चैः रुदितवान् सुधाकरः चलनचित्रं पश्यितवान् पश्यवान् दृष्टवान् सुधाकरः चलनचित्रं दृष्टवान् पार्वती मधुरम् इष्टवती इच्छितवती इच्छवती पार्वती मधुरम् इष्टवती गायत्री संस्कृतभाषां जानीतवती ज्ञातवती जातवती गायत्री संस्कृतभाषां ज्ञातवती गायकः गीतं गीतवान् गातवान् गायवान् गायकः गीतं गीतवान् अग्रिमः अभ्यासः माधवः रमेशस्य स्नेहितः सः प्रवासतः इदानीमेव प्रत्यागतः अस्ति रमेशः प्रवासविषये माधवम् एवं विवरणं पृच्छति यथा वासः वसति इति क्रियापदं भवान् कुत्र उषितवान् इदानीम् आत्मानं रमेशं मत्वा
एतेषां शब्दानां साहाय्येन माधवं प्रश्नं पृच्छन्तु। वस्तूनि नयति। भवान् कानि कानि वस्तूनि नीतवान्? स्थलानि पश्यति। भवान् कानि कानि स्थलानि दृष्टवान्? पानीयं पिबति। भवान् किं किं पानीयं पीतवान्? नूतनविषयः जानाति। भवान् कं कं नूतनविषयं ज्ञातवान्? वस्तूनि क्रीणाति। भवान् कानि कानि वस्तूनि क्रीतवान्? पत्रिकाः पठति। भवान् काः काः पत्रिकाः पठितवान्? मित्राणि मिलति। भवान् कैः कैः मित्रैः मिलितवान्? कष्टानि अनुभवति। भवान् कानि कानि कष्टानि अनुभूतवान्? अनुभवाः प्राप्नोति। भवान् कान् कान् अनुभवान् प्राप्तवान्? चित्राणि सङ्गृह्णाति। भवान् कानि कानि चित्राणि सङ्गृहीतवान्? इदानीम् अग्रिमः अभ्यासः अस्ति। अत्र एका मञ्जूषा अस्ति। तत्र केचन शब्दाः सन्ति। ते च शब्दाः एवं सन्ति। रामचन्द्रः मनोरमा प्रातःकाले ह्यः परह्यः गतसप्ताहे गतवर्षे देहलीं पत्रं कार्यं गतवान् प्रेषितवती लिखितवान् दृष्टवती कृतवान्। के शब्दाः सन्ति इति वयं ज्ञातवन्तः। इदानीम् एतेषां शब्दानां साहाय्येन 30 वाक्यानि रचयन्तु इति सूचना अस्ति। वयं केवलं 6 वाक्यानि दर्शयामः। यथा रामचन्द्रः प्रातःकाले देहलीं गतवान्। रामचन्द्रः ह्यः पत्रं लिखितवान्। रामचन्द्रः परह्यः कार्यं कृतवान्। रामचन्द्रः प्रातःकाले कार्यं कृतवान्। मनोरमा गतसप्ताहे देहलीं दृष्टवती। मनोरमा गतवर्षे पत्रं प्रेषितवती। एवमेव अन्यानि अपि वाक्यानि भवद्भिः एव वक्तव्यानि। वयम् अग्रिमे पाठे मेलिष्यामः। नमो नमः।